सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां हृदयस्थो भगवान् मङ्गलाय तनो हरिः। तदेव लगनं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते युगं स्मरामि सीतापते ते युगं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः योऽसामिन्दीवरश्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र तिरुमतिर्मम। अनन्याना चिन्तयन्तो मां ये जना परुपासते तेषां नित्यवे उक्तानां योगक्षेमं वहाम्यहम्। अस्मृते सकलकल्याणं भाजनं यत्र जायते पुरखं तमजं नित्यं भजामि शरणं हरिं। सर्वेष्वारम्भकारेषु श्रेयस्त्रिभुवनेश्वरः देवादिशङ्करा सिद्धिं रामो चाञ्जनार्दनः। बोलो गणेश भगवान की जय। यहाँ से चल सबको ऐसा 4 बार यहाँ से निकालना है। ओम श्री सदाशिवाय नमः। समर्पयामि। ओम श्री सदाशिवाय नमः। सर्वदेवता।